व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फुटिगुरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सर्वे सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। पूर्वदिने तावत् तत्र किंगितिचै सूत्र विचार प्रसंगे भगवता कात्यायनेन एकं वार्तिकं प्रस्तुतं शचगन्तस्य अंतरंगलक्षणत्वात् इति। अंतरंगलक्षणत्वात् अत्र इयमो कृतयोः अनुपदत्वात् गुणो न भविष्यति एवं रूपेण तत्र कल्पितम्। एतस्य विषये प्रयोगाः तत्र दत्ताः आसन्। तत्र री धातुः पी धातुः धी धातुः रीपि गतौ अर्थे वर्तेते। धी धारणे एतेषां त्रयाणामपि धातूनाम् उदादिगणे पाठात् तत्र श प्रत्ययः भवति। तत्र री धातुः पी धातुः धी धातोः अत्र लट्लकार प्रथम पुरुषैकवचने ती प्रत्यये श इति विकरणे अनुबंधादिलोपे कृते सति री आति पी आति धी आति इत्यवस्थायाम् अत्र श विकरणस्य षित्वात् अपित्वाच्च एतत् अत्र गिन्वत् भावः भवति। तस्य आर्धातुके परे तस्मिन् आर्धातुके परे री घटकस्य पी घटकस्य धी घटकस्य इकारस्य सार्धातुकार्धातुक सूत्रेण या गुणस्य प्राप्तिर्भवति किंचित् सूत्रेण तस्य निषेधः जायते इति तन्निमित्तग्रहणस्य अत्र उच्यते। यदा तन्निमित्तग्रहणं क्रियते तर्हि अत्र दोषः स्यात् इति पाठः वर्तते। अत्र यद्यपि तत्र निषेधः अनेन सूत्रेण एवं प्रादुद्रुवत् प्रासुस्रुवत् अत्र द्रु धातुः स्रु धातुः तत्र णिचि सति लुङ्लकारे तत्र चिलेः स्थाने चङ् प्रत्यये द्वित्वादिकार्ये सति अत्र प्रादुद्रु अत इत्यादौ अत्रापि चङः ङित्वात् तस्मिन् परे अत्र किञ्चित् गुणनिषेधः भवति। तेन अत्र सर्वत्र इयं उवं एतयोः आदेशयोः विधाने सति एते प्रयोगाः सिद्ध्यन्ति इति स्वरूपं वर्तते। अत्र प्रश्नः भवति भवतु नाम अत्र गुणस्य शनिमित्तकस्य गुणस्य प्रतिषेधः तस्यङित्वात् एवं चङ् निमित्तकस्य गुणस्य निषेधः तस्यापि ङित्वात्। किन्तु तिप् प्रत्ययम् आदाय अत्र तत्र पुगन्तरभूतेन गुणस्य प्राप्तिः भवितुमर्हति तन्निमित्तग्रहणेपि। अतः अत्र दोषः जायते इति प्रश्नः। तस्य समाधानं वदति स्वयमेव वार्तिककारः शचगन्तस्य अंतरंगलक्षणत्वात् अंतरंगलक्षणत्वात् इयमो कृतयोः अनुपधत्वात् गुणो न भविष्यति। यतो यत्र उबधत्वं नास्ति। कथम् उबधत्वं नास्ति? यदा उवं क्रियते तदा उवङः सत्वात् इयङः सत्वात् अत्र उभयोर प्रवृत्तिर्भवति।
यङोः प्रवृत्तिः भवति गुणयोः अपि तत्र गुणस्य प्रवृत्तिर्भवति। अत्र भाष्यकारः कथयति यत्र अंतरंगलक्षणतात् अत्र इयमो कृतयोः पूर्वं इयम् इति भवति अनन्तरम् अनुपधत्वात् तत्र गुणः न भवति। अनुपधत्वं कथं यतो उवङ् इत्यत्र वा घटका यः आकारः तस्य तत्र प्रवृत्तिः भवति तस्य अकारस्य तत्र सत्त्वात् अत्र तन्निमित्तकः प्रतिषेधः सिद्ध्यति इति। अत्र अथ च प्रासुस्रुवत् प्रादुद्रुवत् इत्यत्र तु अन्तरङ्गत्वात् द्वितीयस्यैव प्रवृत्तेः इति तत्र समाहितम्। अनया रीत्या अत्र समाधानं विहितम्। अत्र पुनः भाष्यकारः कथयति एवं क्रियते चेदं तन्निमित्तग्रहणं न कश्चित् दोषः भवति। अत्र तन्निमित्तग्रहणे कृते कुत्रापि दोषः नास्ति। पुनः कथयति इमानि च भूयः तन्निमित्तग्रहणस्य प्रयोजनानि हतः हतः उपोयते अव्यत लौयमानि पौयमानि नैनिक्ते इति। अत्रापि तत्र कथं भवति अत्र हन धातु हथ तत्र वर्तते। हन धातोः यदा लट्नकारस्य द्वितीयैकवचन प्रथम पुरुषस्य द्वितीय तत्र द्विवचने तस् प्रत्ययः मध्यम पुरुषे अपि द्विवचने तत्र थस् प्रत्ययः। अत्र हनथस् इत्यवस्थायाम् अत्र शप भवति। अधिप्रवृत्तिभ्यः शपः इति सूत्रेण शपः लुग् जायते। हनथस् इत्यवस्थायां यत् सूत्रं वर्तते अनुदात्तोपदेश बनति तनोत्यादीनाम् अनासिक लोपो किज्झलो किङ्गिति अनेन सूत्रेण अत्र हन घटकस्य नकारस्य लोपः भवति तेन हतः हतः इति रूपं सिद्ध्यति। अत्र शपः इत्यत्र शप निवृत्यते अकारोपि निषेधः निवर्तते षघटकः अकारः तो तस्य सत्वात् अतः अधः इत्यत्रापि तो इति प्रत्यामादाय थो इति प्रत्यामादाय अत्र गुणस्य प्रवृत्तिर्न भवति। अर्थात् सर्वधातुकः धातुः इत्यनेन गुणः तत्र प्राप्तिर्भवति। ह घटकस्य अकारस्य स्थाने गुणः कः स्यात् अकारः एव स्यात् इति कृत्वा अत्र तन्निमित्तग्रहणं नास्ति। यतोहि तत्र इक नास्ति इकलक्षणः गुणः अत्र वर्तते। अतः एतस्य गुणस्य प्रवृत्तिः अत्र तु न स्यात्। किन्तु कदाचित् कोऽपि कथयति तर्हि तत्र प्राप्तिः तथा भावयति। एवं उपोयते अव्यत इत्यादौ अपि तथैव वर्तते। एवं तत्र अव्यत इत्यत्रापि आङ् इति तत्र वर्तते उपोयते अव्यत इत्यत्र। अत्र उपोयते उप इति आदाय यः धातुः भवति ऊयते इति रूपं वर्तते। वे तन्तु संताने धातोः तत्र यदा कर्मणि लकारः तो प्रत्यये अत्र यकि कृते गुणस्य प्राप्तिः भवति गुणः निषिध्यते कित्वा तत्र गुणः न भवति। यक यक् यतो हि कित्तो कित् वर्तते। उप इत्यत्रावस्थायाम् अत्र गुणः जायते। तो तन्निमित्तग्रहणस्य एतद् प्रयोजनं वर्तते। अत्रापि तत्र उकारस्य गुणः न भवति। एवं अव्यत इत्यत्रापि तथैव लौयमानिः पौयमानिः इति तत्र प्रयोगः इय प्रत्ययः लूयमान शब्दात् पूयमान शब्दात् अत्र अत इय सूत्रेण अत्र इय प्रत्यय आदिवृद्धौ सत्यां लौयमानिः पौयमानिः इति रूपं सिद्ध्यते। एवं निज धातोः अत्रापि यङ्लुक् तत्र ने निक्ते इति रूपं भवति। अत्र
नैनिक्ते इति तत्र अयं धातुः भवति तत्र जुहोत्यादिगणे निज धातु अत्र तत्र लट् लकारः त प्रत्ययः तस्मै तत्र एत्वे निजते इति भवति शप भवति शपः श्लुभ जायते श्लौति द्वितीये निज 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 अत्र अभ्यासस्य गुणे ने निज ते इति भवति जकारस्य कुत्ते सति नैनिक्ते रूपं जायते। एवं अत्रापि यह गुणः वर्तते निज तत्र निज घटकः यह इकारतस्य पुगन्ध लघु गुणस्य प्राप्तिर्भवति तस्यापि अत्र निषेधः भवति श्लौ तत्र शपः तत्र ते इत्यस्य कित्वात्। एवं एतान्यपि प्रयोजनानि अत्र दत्तानि सन्ति एवं भूतः भाष्यकारः अत्र स्थापयति। तस्मिन् विषये भाष्यकारः समाधानं वदति नैतानि सन्ति प्रयोजनानि अर्थात एतानि तन्निमित्त ग्रहणस्य तत्र भूयः प्रयोजनानि यत् कथितानि सन्ति तानि न भवितुमर्हन्ति। कथं तो तत्र क्रमशः एतेषां प्रयोजनानां निरासं विदधाति भाष्यकारः। हतो हतः इति प्रसक्तस्य अनभिनिर्वृत्तस्य प्रतिषेध निवृत्ति शक्या कर्तुम्। तो प्रसक्तस्य अनभिनिर्वृत्तस्य अर्थात यस्य प्राप्तिर्भवति तत्र प्रसक्तस्य अनभिनिर्वृत्तस्य अर्थात तस्य निवृत्तिर्न भवति तत्र प्रतिषेधे निवृत्तिः कर्तुं शक्यते। अत्र हतः इत्यत्र ह घटकः यः अकारः सः केनापि तत्र केनापि सूत्रेण सः अकारः अत्र न प्रसक्तः न च अभिनिर्वृत्तः येन तत्र प्रतिषेधे तस्य निवृत्तिः कर्तुं शक्नुयात्। अपि तु अयम् अकारः वर्तते सः धातुपदेशावस्थायामेव वर्तते अतः तस्य निवृत्तेः आवश्यकता एव नास्ति। तत्र एतत् सूत्रं किं कुर्यात् तस्य प्रवृत्तिरेव न जायते। एवं च उपूयते औयत लौयमानि पौयमानि इत्यत्र अत्र यः गुणः उपेति इत्यत्र भवति औयति इत्यत्र भवति यः वृद्धि लौयमानि पौयमानि इत्यत्र भवति अत्र गुणवृद्धि बहिरंगे भवता इंगित चेति सूत्रेण यः प्रतिषेधः सः अंतरंगः यदा प्रतिषेधं विधातुम् एतत् सूत्रं तत्र गच्छति तत्र गुणः वृद्धिरेव तत्र असिद्धं भवति असिद्धं बहिरंगम् अंतरंगे असिद्धत्वादेव तत्र प्राप्तिर्न जायते किञ्चित् चेति प्रतिषेधस्य अतः अत्रापि न दोषः। नैनिक्ते इत्यत्रापि तथैव वर्तते। अत्र परेण रूपेण व्यवहितत्वात् पररूपं किं वर्तते निज इति तस्य व्यवहितत्वात् अत्रापि निषेधस्य प्रवृत्तिर्न भवति यतोहि अंगस्य गुणः भवति स तत्सम्बन्धात् अभ्यासस्य इकः इत्यर्थः अभिमान इति रूपेण तत्र स्वरूपं जायते। किन्तु किमस्ति अत्र उत्तर तत्र यः अभ्यासः वर्तते सः कार्य वर्तते परेण रूपेण अर्थात निज इत्यस्य व्यवधानात् अत्र प्रतिषेधः भवति अर्थात तत्र गुणस्य निषेधः न प्रवर्तते यतोहि किद् प्रत्याव्यवहित पूर्वत्व विशिष्टस्यैव इकः गुणस्य निषेधः भवति अनेन सूत्रेण। एवं तत्र उक्तम् आसीत् यत् उपधा विषये उपधार्थेन तावन्नार्थः धातु इति वर्तते धातुं किञ्चित् परत्वेन विशेषयिष्यामः अर्थात कित प्रत्यय परे धातु संबंधी या इक तस्य गुणस्य निषेधः भवति एवं रूपेण एतस्य अर्थः स्यात्। तर्हि कित प्रत्यय सार्वधातुके अर्धातुक संज्ञके किञ्चित् प्रत्यये परे तत्र गुणवृद्धि प्राप्नुतः तयोर्निषेधः भवति एवं रूपेण एतस्य सूत्रस्य अर्थः भवति। प्रश्नः भवति यदि धातुर्विशेष्यते विकरणस्य न प्राप्नोति अर्थात यदा एवं उच्यते
यद किदगिद प्रत्यावहित पूर्वत्व विशिष्टस्य धातु संबंधी यह इक तस्य गुणः भवति तस्य गुणस्य निषेधः भवति प्राप्तस्य गुणस्य निषेधः भवति इत्येतत् सूत्रेण। तर्हि यत्र किदगिद प्रत्यावहित पूर्वत्व विशिष्टः धातुः नास्ति विकरण प्रत्ययः वर्तते तस्यापि गुणस्य प्राप्तिर्भवति तस्य निषेधः कथं स्यात् इति प्रश्नः। एतस्य समाधानं भाष्यकारः तत्र अग्रे कथयिष्यति। पूर्वम् अत्र शङ्कां ददाति यथा चिनुतः सुनुतः लुनीतः पुनीतः इति वर्तते। अत्र ची चयने धातुः वर्तते तस्मात् लट् लकारे तत्र प्रथम पुरुष द्विवचने तस् प्रत्ययः श्नु भवति। ची नु तस् सु नु तस् इत्यवस्थायां ची घटकस्य इकारस्य सु घटकस्य कारस्य श्नु इत्यस्य सार्वधातुकत्वात् ङित्वात् अत्र गुणनिषेधः भवति। तस् प्रत्यये परेपि अत्र नु घटकस्य उकारस्य गुणस्य प्राप्तिर्भवति सार्वधातुकार्धातुके इति सूत्रेण ङित्य सूत्रेण तस्य निषेधः भवति। चेदत्र धातुः विशेष्यते किद्गिति तेन तर्हि अत्र तु नु यः विकरण प्रत्ययः वर्तते घटकः यः उकारः इति वर्तते सा किद्गिद् प्रत्यावहित पूर्व विशिष्टः यद्यपि अस्ति किन्तु धातु संज्ञकः सः नास्ति। अर्हि किञ्चित् सूत्रस्य निषेधः एव न प्रवर्तेत। एवं लुनीतः पुनीतः इत्यत्रापि तथैव वर्तते। भाष्यकारः कथयति नैष दोषः विहित विशेषणं धातुग्रहणं धातोर्यो विहितः धातुर्नाम धातोर्यो विहितः तस्य तो धातोर्विहितः कः वर्तते नु वर्तते श्नु इति वर्तते घटकस्य उकारस्य अत्र नि घटकस्य ईकारस्य तत्र गुणस्य प्रवृत्ति स्यात् तस्य निषेधोऽपि स्यात्। तदा उच्यते यदा धातोः धातु विशेषणं विहित विशेषणं धातोर्विहितः यः प्रत्ययः तस्य भवति तर्हि धातुग्रहणं धातु विहितं धातु विशेषणं धातोर्यो विहितः एवं रूपेण चेदर्थः तर्हि धातुरेव न स्यात्। अत्र चिनुतः सुनुतः इत्यत्र ची घटकस्य इकारस्य नु सु घटकस्य उकारस्य अत्र गुणस्य प्राप्तिरेव न स्यात्। तदा किं करणीयं तदा उच्यते नैवं विज्ञाते धातोर्विहितस्य किङ् इति कथं तर्हि धातोर्विहिते कितिकिति प्रत्यये धातुः विहितः यः कितिकिति प्रत्ययः तस्मिन् परे यः इक् तस्य गुणस्य निषेधः भवति। अत्र किद्गित् प्रत्यये पर धातु विहितः किद्गित् प्रत्ययः वर्तते कः अत्र तस् प्रत्ययः तदव्यवहित पूर्वोक्त विशिष्टः इक् भवति नु घटकः इकारः उकारः नि घटकः ईकारः तस्य गुणवृद्धेः निषेधः भवति। एवं रूपेण तत्र समाधानं दत्तं वर्तते। एवं समाधाय तदा एतस्मिन् समाधाने सति अत्र अर्थः भवति किञ्चित् सूत्रस्य धातोर्विहिते किद्गित् प्रत्यये परे तदव्यवहित पूर्व विशिष्टः यः धातुः विकरणो वा तस्य अवयवभूतः यः इक् तस्य गुणः न भवति वृद्धिर्न भवति एवं रूपेण तत्र समाधानं जायते। एवं व्याख्यानेपि पुनः समाधानान्तरम् अथवेत्यनेन दत्तं तस्य किं प्रयोजनम्? तत्र उच्यते अत्र किङ्गिति चेत् सूत्रे धातोर्ग्रहणं यद् भवता क्रियते तत् धातुग्रहणं कथं स्यात्? तदा उच्यते न धातुलोप आर्धातुक इति सूत्रात् धातुग्रहणं स्वीक्रियते। तदा उच्यते न धातुलोप आर्धातुक धातुकं न धातुपे आर्धातुके अत्र एतत् सूत्रं यद्वर्तते तत्तु प्रत्याख्यातं कात्यायनेन भाष्यकारेण। तर्हि तत्र धातुग्रहणस्य अत्र
अभावात् कथम अयम अर्थ एतत् सूत्रस्य भवितुमर्हति इति प्रश्नः। अयम च प्रश्नः न धातुलोप आर्धातुके इति सूत्र प्रत्याख्यान पक्षे भवितुमर्हति। चेत् प्रत्याख्यान पक्षः नास्ति तर्हि अथवा इति कथनस्य प्रयोजनं किं स्यात् इति विचारणीय विषयः वर्तते। यद्यपि एतस्मिन् विषये कुत्रापि तथा व्याख्यानं नास्ति तथापि किञ्चित् अयं जनः विचारयति। यतो हि सूत्रस्य यत् स्वरूपं वर्तते केवलं किङ्गिति च इत्येव वर्तते। इको गुणवृद्धि इति सूत्रं सर्वम् अनुवर्तते। अत्र तन्निमित्त ग्रहणं करणीयम् इति भाष्यकारेण साधितम्। अतः कित् कित् किन्निमित्ते इग्लक्षणे गुणवृद्धि न भवतः इति सूत्रार्थः निष्पद्यते। न धातुलोप आर्धातुके इति सूत्रस्य अत्र अनुवृत्तिरेव न भवति, केवलं न इत्यस्य अनुवृत्तिर् जायते। अत्र धातुलोप आर्धातुके इत्यस्य अनुवृत्तिर्न भवति चेत् सम्पूर्णं सूत्रं प्रत्याख्यायते इति कृत्वा अत्र धातुग्रहणं न भवति इत्युच्यते। तर्हि न इत्यस्य अनुवृत्तिः कथं जायते? तेन न इत्यनुवृत्त्यभावे अत्र निषेध प्रवृत्ति निषेधार्थः एव एतस्य सूत्रस्य न स्यात्। अतः अयमपि दोषः वर्तते। अनेन ज्ञायते एतस्य सूत्रस्य प्रत्याख्यानं न भवति, न धातुलोप आर्धातुके सूत्रस्य प्रत्याख्यानाभावे तत्र न इत्यस्य अनुवृत्तिः भवितुं शक्यते। अतएव किद्गिन्निमित्ते इक्लक्षणे गुणवृद्धिः न भवतः इति सूत्रार्थः एतस्य सूत्रस्य निष्पद्यते। अतः अत्र धातुलोपः अत्र न भवति। अतः अयम् अर्थः यः विहितः तर्कशक्त्या धातुर्विहिते किङित्यनन्तरो यो धातुः विकरणो वा तस्य अवयवभूतस्य इकः अथवा इगन्तस्य अङ्गस्य गुणस्य निषेधः भवति एवं रूपः यः अर्थः क्रियते सः अर्थः न भवितुमर्हति। कथं? धातुग्रहणस्य अत्र अभावात्। यतो हि यत्र यत्र स्वरितत्वं प्रतिज्ञायते तस्य तस्यैव अनुवृत्तिर् उत्तरसूत्रेषु जायते। न धातुलोपार्धातुके इति सूत्रे विसूत्रे न इत्यत्रैव स्वरितत्व प्रतिज्ञानं जायते। अस्मात् हेतोः उत्तरसूत्रेषु न इत्यस्यैव अनुवृत्तिर्भवति। धातुलोप इति समुदायस्य आर्धातुके इति समुदायस्य अथवा धातुलोप घटकस्य धातोर्वा अत्र अनुवृत्तिर्न जायते। यद्यपि धातुलोप इत्युक्ते तत्र धातुपदस्य लोपपदस्य सहैव पठनात् एक योग निर्दिष्टानां सहैव प्रवृत्ति सहैव निवृत्ति इति रीत्या उभयोः तत्र अनुवृत्तिर्भवितुमर्हेत्। अतः धातुलोप यत्र वर्तते तत्रैव किञ्चित् सूत्रस्य प्रवृत्तिः स्यात् इत्येव वक्तुं शक्यते। यद्यपि क्वचित् एक देशोऽप्यनुवर्तते इति रीत्या केवलं धातुग्रहणस्यापि विषये किञ्चित् वक्तुं शक्यते, तथापि एतत् सर्वं भगवता भाष्यकारेण न किमपि कथितं। तस्य कारणम् इत्येव वर्तते तत्र स्वरितत्वप्रतिज्ञानं केवलं न इति पदे एव वर्तते, अन्यत्र नास्ति इति वक्तुं शक्यते। समाद्धेतोः तर्हि एतस्य समाधानं कथं स्यात् इत्युक्ते तत्र इत्थं विचारे तत्र भगवान् भाष्यकारः अन्यत् समाधानं विदधाति। अथवा कार्यकालं हि संज्ञा परिभाषां यत्र कार्यं तत्र द्रष्टव्यं पुगन्तलघुपदस्य गुणो भवति इत्युपस्थितं भवति, किङिति न इति उपस्थितं भवति। अर्थात् तत्र चिनुतः सुनुतः लुनीतः पुनीतः इत्यादिषु अथवा तत्र उपोयते औयत इत्यादि स्थलेषु यत्र कुत्रापि किञ्चित् परे गुणस्य प्राप्तिर्भवति तत्र संज्ञा विषये परिभाषा विषये तत्र नियमः वर्तते कार्यकालं संज्ञा परिभाषा। यदा कार्यं
तत्र कार्यं प्रवर्तते। पुगन्तलघुधस् इति विधिसूत्रम्, किन्तु किङ्गिति च इति सूत्रं यद् वर्तते तत् निषेधसूत्रम्। भाष्यकारः निषेधसूत्राणामपि गणना परिभाषा शास्त्रे करोति, अतः किङ्गिति च इति सूत्रमपि परिभाषा शास्त्रं भवति। अतएव तत्र परिभाषेन्दुशेखरे कार्यकालं संज्ञा यथोद्देशं संज्ञा परिभाषां कार्यकालं संज्ञा परिभाषाम् इति परिभाषयोः व्याख्याने तत्र निषेधसूत्राणामपि तत्र परिभाषासूत्रविषये एव अंगीकारः वर्तते तेषां समेषां सूत्राणां। तेन अत्र किङ्गिति सूत्रं तत्रैव प्रवर्तते। यदा तत्र पुगन्तलघुधस्य गुणो भवति अर्थात् पुगन्तलघुधस्य इति विधिसूत्रं यदा प्रवर्तते तदैव यत्र किद्गिद् वर्तते तत् किङ्गिति सूत्रमिति प्रवर्तते। तत्सूत्रम् आगत्य कथयति कित् गिन् गिन् निमित्ते इगलक्षणे गुणवृद्धि न भवतः तेन अत्र प्रवृत्तिर्जायते। एवं रूपेण तत्र समाधानं वक्तुं शक्यते। येन चिनुतः सुनुतः लुनीतः पुनीतः तत्र दोषः न भवति। एवं अन्यत्रापि दोषः तत्र उपोयते अव्यत लौयम इत्यत्रापि दोषः न भवति। एवं रूपेण समाहितः। एतस्य समाधानस्य अनन्तरं तत्र पुनः अपि काचन शंका भवति, अथवा यद् एतस्मिन् ग्रहणं तदनवकाशं तस्य अनवकाशात् गुणवृद्धि न भविष्यति। तत्र उच्यते एवं वक्तुं शक्यते। किं वक्तुं शक्यते? यत् एतस्मिन् योगे किद् ग्रहणं तदवकाशम्। तत्र एतस्मिन् योगे नाम एतस्मिन् सूत्रे यत्किद् ग्रहणं वर्तते चेत् एतस्य प्रवृत्तिरेव न स्यात् तर्हि एतत्सूत्रं व्यर्थं स्यात्, अनवकाशा विधिरुपबाधः भवति। अतः यत्र किद् प्रत्ययः वर्तते तो किद् प्रत्यय निमित्तक तदव्यवहित पूर्वत्व विशिष्टः यः तद अवयभूतः इति पुगन्त लघुधस्य ग्रहणात्, तो तेन अत्र किद् प्रत्याव्यवहित या किद् निमित्तक यः पुगन्ते पुगन्तं यदंगम लघुपदम यदंगम तस्य अवयवः यः इक् तस्य गुणवृद्धि न भवतः। एवं रूपेण तत्र एतस्य गुणः न भवति। एवं रूपेण एतत्सूत्रस्य यत्र वृद्धि प्राप्ते तत्र वृद्धिर्न भवति। एवं रूपेण तस्यापि अर्थः कर्तुं शक्यते। अनया रीत्या एतस्य समाधानं भवितुम् अर्हति। अनन्तरं भाष्यकारः पुनः अपि कथयति यत् आचार प्रवृत्तिर्ज्ञापयति भवति उपधा लक्षणस्य गुणस्य प्रतिषेध यदं त्रिशीघ्रदि धृषि क्षिपे कुनु इति इकोझल हलन्ता चेति कुनु सनौ कितौ करोति। पूर्वं यानि समाधानानि दत्तानि तानि सर्वाणि तत्र कल्पनया अथवा भिन्न व्याख्यया उपात्तानि सन्ति। अधुना तत्र यत् समाधानं दीयते तत्र सूत्रकार रीत्यैव तत् समाधानं दीयते। अतएव कथयति आचार प्रवृत्तिर्ज्ञापयति। आचार्यः जानाति यत् कित् परे ङित् परे कित् ङित् ङित् प्रत्यये परे तन्निमित्तकः यः इकुद्देश्यः गुणः वृद्धिर्वा तौ न भवतः इति सूत्रार्थः तस्य निष्पद्यते। अत्र प्रयोजनं भवति यथात्र त्रिशीघ्रेधि धृषि क्षिपे कुनु, अत्र कुनु प्रत्ययः भवति। कुनु इत्यत्र
कित भवति सः। अत्र अत्र कित्वं कथं वर्तते, तो अत्र कित्करणं किमर्थं वर्तते, तो कित्करणं सर्वत्र गुणवृद्धि निषेधार्थमेव भवति। अत्रापि यत् कित्करणं वर्तते तर्हि गुणवृद्धि निषेधं विना किमपि अन्यत् प्रयोजनं भवेत् चेत् तर्हि कित् ग्रहणं तत्र सार्थकं स्यात्। किन्तु कित् करणं तत्र किमपि भिन्नं प्रयोजनं न दृश्यते। यतोहि कुनुः इत्यत्र कित् करणं किमर्थं वर्तते, यत्र शीघ्रधि धृशिक्षिप धातोः यः इक् तस्य गुणः वृद्धिर्वा न भवेत्, एतदन्त कित् करणं वर्तते। एवं इको झल् इति सूत्रं यद् वर्तते, यः इगन्तात् झलादि सन् यः वर्तते तस्य कित्वं विदधाति। एवमेव हलन्ताच्च इति सूत्रं वर्तते, इक् समीपात् हलः परः यः झलादि सन् सोऽपि कित् भवति। अत्रापि सनः कित् करणं किमर्थम्, एतदर्थमेव वर्तते यत् सन् परे तत्र गुणः न भवेत्। यथा अत्र विभित्सति इत्यत्र सन् परे भिदघटकस्य इकारस्य तत्र गुणः न भवति। एवमेव बुभूषत् इत्यत्र भू इत्यस्य गुणः न भवति सनः कित्वात् इति किद्ग्रहणस्य तत्र तात्पर्यं वर्तते। प्रश्नः भवति तत्र ज्ञापन प्रकारः कः स्यात्, कथं तत्र ज्ञापनं भवति, कथं कृत्वा ज्ञापनं। तत्र भाष्यकारः समादधाति कित् करणे एतत् प्रयोजनं गुणः कथं न स्यात् इति। तो कित् करणस्य प्रयोजनं यद् गुणः कथं न स्यात्, गुणस्य प्रतिषेधः कथं स्यात्। यदि चात्र गुण प्रतिषेधः न स्यात् कित् करणम् अनर्थकं स्यात्। तत् पश्यति तु आचार्यः भवति उपधा लक्षणस्य प्रतिषेधः इति ततः कुनु सनौ कितौ करोति। तो एवं तत्र पुगन्तलघुधे सूत्र विषयेपि तत्र एतद् निषेधशास्त्रं प्रवर्तते। एतदर्थमेव तत् कित्करणं वर्तते। अत्र पूर्वं ये प्रयोगाः दत्ताः आसन् तत्र तन्निमित्त ग्रहण विषये तत्र भाष्यकारः तत्र केषाञ्चित् तत्र स्वरूपम् उक्तवान् आसीत् उपधारोरवीत्यर्थम् इति। उपधार्थं रोरवीत्यर्थं च, उपधार्थं तावत् भिन्नः भिन्नवान् रोरवीत्यर्थम्। तो भिन्नः भिन्नवान् इत्यत्र कथं प्रवृत्तिर्भवति एतद्विषये समाधानं वार्तिककारेण भाष्यकारेण च प्रदत्तम्। अत्र रोरवीत्यर्थे रोरवीति, अत्र रोरवीति रू धातोः यगलुगन्तस्य प्रयोगः वर्तते रोरवीति। अत्र तत्र रू घटकस्य उकारस्य गुणे सति अवादेशे ईटि परे रोरवीति रूपं सिद्ध्यति। अत्रापि किंगिति च इति सूत्रेण गुणनिषेधः कथं न भवति इति प्रश्नः जायते। तो तत्र उच्यते रोरवीत्यर्थेनापि नार्थार्थात् रोरवीत्यर्थं यत् तन्निमित्तग्रहणं क्रियते तत् उचितं नास्ति। किंगित्युच्यते अर्थात् गित् ङित् कित् ङित् कित् ङित् गित् परे तन्निमित्तकः यः गुणः तस्य इका स्थाने जायमानः सः न भवति इति सूत्रार्थः जायते। रोरवीति इत्यत्र यः तिब् वर्तते स तु पित् अस्ति, तो तस्य पित्वात् अत्र गुणस्य प्रवृत्तिरेव न स्यात्। प्रवृत्तौ सत्यां निषेधः, यदा प्रवृत्तिरेव नास्ति तर्हि निषेधः अपि न स्यात्। अतः न चात्र किद्गितं पश्यामः। तदा उच्यते
भवान् इत्थं वदति, किन्तु अत्र एकः प्रत्ययः अपरः अपि आसीत्। कश्च सः? यङ् प्रत्ययः। तस्य यङोचि इति सूत्रेण तस्य लोपः भवति। तो सः यः प्रत्ययः सः ङित् प्रत्ययः, तो तन्निमित्तकः यः अत्र गुणः भवितुमर्हति, रुघटकः गुणः, तर्हि तस्य निषेधस्तु भवितुमर्हेत्, अतः तन्निमित्तग्रहणं करणीयम्। तदा उच्यते यङोचि च इति सूत्रेण यः यङः लोपः भवति सः तत्र लुक् शब्देन तस्य लोपः, अतः अत्र नलुम्ताङ्गस्य इति निषेधः तत्र प्रवर्तेत। नलुम्ताङ्गस्य इति निषेधस्य तत्र सत्त्वात् प्रत्ययलोप प्रत्ययलक्षणेन यङः अग्रहणात् तन्निमित्तकस्य गुणस्य प्राप्तिरेव नास्ति, तर्हि किञ्चित् सूत्रं तत्र आवश्यकं नास्ति इति वक्तुं शक्यते। तो न लुम्ता तस्मिन् इति प्रत्ययलक्षण प्रतिषेधः। तदा उच्यते अथापि लुम्तङ्गस्य उच्यते एवमपि न दोषः, कथं न लुम्ता लुप्ते अङ्गाधिकारः प्रतिनिधिस्ते, किं तर्हि योऽसौ लुम्ता लुप्ते तस्मिन् यदङ्गं तस्य यत् कार्यं तन्न भवति। अर्थात अंग कार्यं निषेधते, यत्र अंग कार्यं नास्ति तस्य निषेधः न भवति। न लुम्ताङ्गस्य इति सूत्रं किं करोति, तो लुमता शब्देन लुप्ते तन्निमित्तकम् अंग कार्यं न स्यात् इति तत्र सूत्रार्थः। योऽसौ लुमता लुप्यते तस्मिन् यत् अंगं तस्य यत् कार्यं तन्न भवति इति यत्र सूत्रं वर्तते तस्य अधिकारः। अथ अथापि अंगाधिकारः प्रतिनिधिष्यते, यदा उच्यते अत्रापि अंगाधिकारः, तर्हि अंगाधिकारस्य सत्त्वात् अत्र कथं प्राप्तिः स्यात् तस्य, तत्र सूत्रप्रवृत्तिरेव न स्यात्। यद्यपि इत्थं वक्तुं शक्यते इकोचि विभक्तौ तत्र आचिग्रहण सामर्थ्यात् न लुम्ताङ्गस्य इति अयं निषेधः तत्र अनित्यः अपि स्वीकृतः वर्तते। तद्दृष्ट्या अत्र लुप्तमपि यङमादाय तन्निमित्तकस्य अस्य प्राप्तः यः गुणः तस्य निषेधः किञ्चित् सूत्रेण भवितुमर्हति। अतएव कथयति अथापि अंगाधिकारः प्रतिदृश्यते एवमपि न दोषः, अर्थात् तथा स्वीकारेऽपि यत्र दोषः न भवति। कथं? कार्यकालं संज्ञा परिभाषम् यत्र कार्यं तत्र द्रष्टव्यं, सार्वधातुकार्धधातुक गुणः भवति, उपस्थमिदं भवति किङ्गिति न, अर्थात् सार्वधातुकः गुणस्य प्राप्तिर्जायते, तत्र किङ्गिति च सूत्रं प्रवर्तते, तेन अत्र निषेधः भवति। अतः तन्निषेधार्थम् एतत् आवश्यकम्। तात्पर्यं किं भवति एतस्य, अर्थात् अत्र यः गुणः वर्तते तस्य निषेधः, तस्य प्राप्तिः पूर्वं यङ् प्रत्ययम् आदाय वर्तते, ति प्रत्ययम् आदाय न वर्तते इति तत्र कथनमस्ति। अतः अत्र गुणः न भविष्यति इति प्रश्नस्य आशयः। किन्तु अत्र समाधानं भगवता भाष्यकारेण कार्यकालं संज्ञा परिभाषम् इति नियम आदाय दत्तवान्, यत्र कार्यं तत्र द्रष्टव्यं, तो सार्वधातुक इति गुणः भवति, उपस्थमितो किङ्गिति च, तो अत्र कथं स्यात्? तदा उच्यते अत्र यदा सूत्रार्थः भवति पूर्वम् इत्थं विचारणीयं यत् निषेधशास्त्रस्य परिभाषात्वं कथं जायते, पूर्वम् इत्थं विचारणीयम्। अत्र एवमस्ति, यदा कस्यापि विधिशास्त्रस्य तत्र शाब्दबोधः क्रियते, वाक्यार्थबोधः क्रियते, तत्र एकः नियमः यत् अपवादशास्त्रं निषेधशास्त्र अपवादशास्त्र विषयं
निषेध शास्त्र विषयं परित्यज्यैव स्वस्मिन् विषये तत्शास्त्रं प्रवर्तते। अतएव यदा सार्वधातुकार्धातुकयोः इति सूत्रस्य वाक्यार्थः क्रियते तत्र किंगित्यै सूत्रं प्रवर्तते। स कथयति किंगित् प्रत्यये परे तन्निमित्तकस्य अंगस्य इगन्तस्य अंगस्य गुणः न भवति इति सूत्रार्थः तत्र जायते। तर्हि सार्वधातुकार्धातुकाभ्यो हि पूर्वत विशिष्टस्य इगन्तस्य अंगस्य गुणस्य यदा प्राप्तिर्भवति तदा किंगित्यै सूत्रं तत्र निषेधाय प्रवर्तते। निषेध शास्त्रस्य तत्सत्वात् निषेध्य शास्त्रस्य वाक्यार्थबोधः एव न स्यात्। तदा तत्र निषेध शास्त्रं किं करोति स्वस्मिन् विषये तत्सूत्रं प्रतिबध्नाति। तेन तस्य सूत्रस्य अर्थः भवति कित गित प्रत्यय भिन्न सार्वधातुक संज्ञक कित गित प्रत्यय भिन्न प्रत्यय निमित्तके ये गुण वृद्धि ते न भवतः। एवं कित गित गिन प्रत्यय भिन्न प्रत्याव्यवहितस्य इगन्तस्य अंगस्य तन्निमित्तके ये गुण वृद्धि ये यह गुणः सह भवति। पुनः श्रवन्तु कित गित गित प्रत्यय भिन्न सार्वधातुकार्धातुक संज्ञक प्रत्ययाव्यवहित पूर्वत्व विशिष्टस्य इगन्तस्य अंगस्य गुणः भवति। तो पश्यन्तु तावत् कित गित गित भिन्न प्रत्ययः यः अर्थात्र भवति सः अर्थः किंगित च इति सूत्र संबंधं विना कथं भवितुमर्हति। अस्माद्धेतोः यथा परिभाषा शास्त्रम् आदाय सूत्रार्थः क्रियते। यदा सार्वधातुकार्धातुको इति सूत्र विषये तत्र परिभाषा शास्त्रं प्रवर्तते तस्मिन् दृष्टे पूर्वस्य एवमेव अंगस्य इत्यस्य अत्र सत्वात् अत्र तावत् षष्ठीय स्थाने योग इति सूत्रस्य प्रवृत्तिर्भवति। अथ च इकः इति विशेषणं तत्र भवति। तस्माद्धेतोः येन विधिस्तदन्तस्य इति परिभाषायाः प्रवृत्तिर्जायते। यतो हि अत्र अंगस्य इति षष्ठी निर्देशः तेन अलोन्त्यस्य इत्यस्य परिभाषायाः प्रवृत्तिर्भवति। किंगित् चेत् निषेधसूत्रं वर्तते तस्यापि प्रवृत्तिर्भवति। एवं रीत्या सार्वधातुकार्धातुक संज्ञक कित गित प्रत्यय भिन्न प्रत्ययाव्यवहित पूर्वत्व विशिष्टस्य इगन्तस्य अंगस्य अन्त्यस्य स्थाने गुणः भवति एवं रूपेण तत्र लक्ष्य संस्कारक महावाक्यं प्रवर्तते। अयं यः सूत्रार्थः एतस्यैव भूतः विहितः तस्य अर्थस्य निष्पादने एतेषां समेषां सूत्राणां योगदानं वर्तते। यथा तस्मिन् निर्दिष्टे पूर्वस्थिति सूत्रस्य योगदानं, षष्ठीय स्थाने योग इति सूत्रस्य योगदानं, येन विधिस्तदन्तस्य सूत्रस्य योगदानं, षष्ठीय स्थाने योग इति सूत्रस्य योगदानं, तथैव किंगिति च इति सूत्रस्यापि योगदानं वर्तते। तो परिभाषावत् व्यवहार विषयत्वात् निषेध सूत्राणामपि परिभाषात्वं तिष्ठति। अतएव अत्र नागेशभट्टः अपि कथयति निषेधे परिभाषा सादृत्यात् परिभाषात्वम् उक्तम् सादृश्यं च निषेध्याकांक्षया तदेकवाक्यता मात्रेण इति बोधते। अर्थात तत्र यथा महावाक्य संपादने तस्मिन् दृष्टे पूर्वस्य षष्ठीय स्थाने योगा येन विधिस्तदन्तस्य अलोन्त्यस्य एतेषां समेषां सूत्राणां योगदानं वर्तते तथैव किंगित् सूत्रस्यापि योगदानं वर्तते इति वक्तुं शक्यते। तो एवं रूपेण अत्र तथा व्यवहारः अत्र कृतः वर्तते। तेन अत्र प्रत्ययलोपे प्रत्ययलक्षणम् इति सूत्रेण यङ् आगच्छति तन्निमित्तक अत्र गुणस्य प्राप्तिर्भवति तस्य गुणस्य निषेधः इदं सूत्रं विदधाति।
अतः यंग निमित्तकः गुणः अत्र न भवति। अत्र यह गुणः दृश्यते रोरवीति इत्यत्र स गुणः तिप् प्रत्यय निमित्तकः भवति। अतः तत्र दोषः नास्ति। तदर्थमेतत् सूत्रम् आवश्यकम्। भाष्यकारः कथयति अथवा छान्दसमेतं दृष्टानुविधिश्छन्दसि, अर्थात रोरवीति एतत् यः प्रयोगः वर्तते सः प्रयोगः तत्र वेदे वर्तते। तो वेदे यथा प्रयोगः भवति तथैव तस्य साधुत्वस्य परिकल्पना भवति। दृष्टानुविधिश्छन्दसि इति तत्स्वरूपं वर्तते। तर्हि अत्र न कश्चन दोषः। छान्दसत्वात् तत्र गुणः तत्र गुणनिषेधः न भवति, गुणः भवति इत्यर्थ इति वक्तुं शक्यते। दृष्टानुविधिश्छन्दसि इत्युच्यते। अत्र दृष्टानुविधिश्छन्दसि एतस्य किं तात्पर्यम्? अत्र दृष्टानुविधिश्छन्दसि इत्यस्य तात्पर्यं वर्तते दृष्टस्य अनुविधि, अर्थात यदा दृष्टम तथा तत्र परिकल्पना भवति। छन्दसि अर्थात वेद विषये एवं एतस्य तात्पर्यं जायते। अत्र यंगोच चैति सूत्रे चकारेण बहुलं छन्दसित्यपि अनुवृत्तिर्भवति। तेन यंग लोक विधानम् अत्र बाहुल्यतया भवति। अतएव तत्र यगन्तस्य यगलुगन्तस्य च उभयोः प्रयोगस्य स्थितिः जायते। एवं विचारः वर्तते। तो एवं समाधानं पूर्वं दत्तवान्। अथवा कथयति बहिरङ्गः गुणः अन्तरङ्गः प्रतिषेधः। गुणः बहिरङ्गः, प्रतिषेधः अन्तरङ्गः। अतः गुणविषये तत्र अन्तरङ्गस्य प्रतिषेधस्य तत्र सत्त्वात् अत्र प्रतिषेध दृष्ट्या गुणस्य असिद्धत्वात् तत्र गुणः न भवति। एतत् समाधानं दत्तम्। पुनः कथयति अथवा पूर्वस्मिन् योगे यद आर्धातुकं ग्रहणं तत् अनवकाशम्, तस्य अनवकाशत्वात् गुणः भविष्यति। अर्थात आर्धातु ग्रहण यत्र वर्तते तत्र अनवकाशं वर्तते, न धातुलोप आर्धातुके। एतस्मिन् सूत्रेपि तत्र आर्धातु ग्रहणं यत् वर्तते तत् आर्धातु ग्रहण सामर्थ्यात् अत्र यंगः तत्र आर्धातु संज्ञकत्वात् आर्धातुके तस्मिन् परे गुणस्य निषेधः भवति। एवं तत्र समाधानं दत्तम्। अनेन आयाति अत्र आर्धातुके परे न धातुलोप आर्धातुके इति सूत्रेण तत्र अनवकाशत्वात् तत्र गुणः भवति। अत्र गुणस्य निषेधः न भवति इत्यर्थः। एवं तत्र समाधानं दत्तम्। तदा अत्र रोरुवीति इति विषयेपि समाधानं जातम्। पुनः तत्र प्रयोगद्वयम् अपरमपि दत्तमासीत् लैगवानः इत्यत्र। एवं रूपेण तत्र प्रयोगः आसीत् तत्रैव लैगवानः कामयते। तो लैगवानः इत्यत्र वृद्धिरस्ति, कामयते इत्यत्र गुणः भवति। कथं तत्र लैगवानः इत्यस्य सिद्धिः? तत्र लैगवानः इति विषये लिगु शब्दः, तो लिगु शब्दात् अत्र हक् प्रत्ययः भवति। तेन लैगवानः इति प्रयोगः भवति। अत्र आयन इति विषये अत्र वर्तते तत्र गुणः भवति। गु इत्यत्र और गुणः इति गुणः भवति। तेन लैगवानः आदिवृद्धौ सत्यां लैगवानः इति प्रयोगः जायते। काम इत्यत्र तत्र कमे ऋणिङ् इति ऋणिङ् प्रत्ययः भवति, काम इति भवति। तत्र ङित्त्वात् आर्धातुकत्वात् तत्र ताप् प्रत्ययः एत्ते कामिते लटि तत्र शपि अनुबन्धलोपे गुणे कामयति इति रूपं जायते। तत्रापि णिङ् वर्तते।
तो तद्दृष्ट्या अत्र गुणनिषेधः कथं न भवति। लैङ्गवान अत्र तत्र कित् वर्तते, तत्र कथं भवति। एवं रूपेण अत्र कश्चन दोषः अत्र प्रदत्तः। तस्मिन् विषये तत्र वार्तिककारः कथयति तद्धित काम्यो ऋग्ग्रहणात्, ऋक् प्रकरणात्, अर्थात लिक्षणो गुणवृद्ध्योपनिषेधः न चैते इगलक्षणे। अर्थात तत्र लैङ्गवानः इत्यत्र यः वृद्धिः भवति, कामयते इत्यत्र यः गुणः भवति, तो अत्र एते गुणवृद्धि तत्र इगलक्षणो गुणवृद्धि एते लिङ्गलक्षणे गुणवृद्धिः नास्तः इत्येवं गुणवृद्धि तयोर्निषेधः भवति। अत्र कश्चन विचारः करणीयः। यतोहि लैङ्गवानः तथा इत्थं वक्तुं शक्यते, किन्तु कामयते इस विषये तथा नास्ति। तो ही कामयते इत्यत्र तु सार्वधातुकार्धातु इत्यनेन गुणः भवति, तत्र गुणस्य निषेधः कथं न जायते इति, तत्र निषेधः कथं स्यात् इति विषये चिन्तनं भवति। तत्र कः विचारः अत्र करणीयः। तदा उच्यते कामयते इति विषये यद्यपि अत्र गुणः तादृशः वर्तते, किन्तु अत्र वृद्धि विषये चिन्तनमस्ति, गुण विषये चिन्तनं नास्ति। अत्र कम धातु यदा णिङ् प्रत्ययः भवति तदा कम घटकस्य क घटकस्य कारस्य या वृद्धिः भवति सः इगलक्षणा नास्ति। अत्र अतुब्धाय इति सूत्रेण अत्र वृद्धिः जायते। तस्मिन् विषये एतत् समाधानं वर्तते। अर्थात् लैङ्गवानः यः वृद्धिः भवति तत् शचमादे इति सूत्रेण, कामयते इत्यत्र यः तत्र वृद्धिः भवति अतुब्धाय इति सूत्रेण, ते गुणवृद्धि तत्र इगलक्षणे न भवतः, अतः एतत् सूत्रस्य प्रवृत्तिरेव भवति इति तत् समाधानं जातम्। पुनः अत्र विचारः भवति लकारस्य ङित्वात् आदेशेषु स्थानित्व प्रसंगः। एतस्य किं स्वरूपम्? एतस्य स्वरूपम् इदम् अस्ति, यथा लङ् लिङ् लुङ् लृङ् एते लकाराः सन्ति। एतेषां स्थाने तिवादयः भवन्ति, तादयः भवन्ति। तर्हि यथा तत्र यतोहि यथा भवति इति भवति रूपम्, भूधातोः तत्र अभवति इति रूपं पश्यन्तु। तावत् भूधातोः अत्र लङ् लकारः भूला इति भवति, अडागमः भवति भू अभूल, लकारस्थाने तिप् प्रत्ययः भवति। अत्र तिप् इति आदेशः, प्रत्ययस्तु ल एव वर्तते, तिप् प्रत्ययः नास्ति, किन्तु ला घटक ला स्थाने विद्यमानः यः प्रत्ययत्वधर्मः तस्य स्थाने भावेन तिपि आदिश्यते, तेन तिप् इत्यपि प्रत्ययः भवति। तो यथा प्रत्ययत्वधर्मः स्थानिभावेन तिबादौ आनीयते तथैव ङित्त्वमपि आगतं स्यात्। तेन तिवादयः तादयः च सर्वे ङिताः स्युः। लङ् लकार विषये, लिङ् लकार विषये, लुङ् लकार विषये, लिङ् लकार विषये। तर्हि तिवादि प्रत्यय परेपि तत्र तदव्यवहितपूर्वोद्दिश्यस्य धातु घटकस्य विकर्ण घटकस्य वा इकः स्थाने तत्र गुणस्य वृद्धिर्वा निषेधः स्यात् इति तत्र वक्तुं शक्यते। इति सर्वं मनसि आदाय लकारस्य ङित्वात् आदेशो स्थानिवत् प्रसंगः इति वक्ति तत्र वार्तिककारः लकारस्य ङित्वात् आदेशो स्थानिवत् भावः प्राप्नोति अचिनवम् असुनवम् अकर्मम्। अत्र ची धातुः, सु धातुः, क्री धातुः एतेषां सर्वेषां लङ् लकारस्य उत्तम पुरुषैक वचनस्य एतानि रूपाणि सन्ति। सर्वत्र अत्र नु घटकस्य उकारस्य गुणे सति
अत्र अचिनवम असुनवमिति अत्र रु घटकस्य उकारस्य रु इत्यत्रापि तत्र यतोहि तनादिकृभ्याम् इति उ प्रत्ययः तस्य उकारस्य गुणे सति अकर्मं रूपं जायते तन्न स्यात् अत्र गुणस्य निषेधः स्यात् अत्रोच्यते लकारसंज्ञत्वात् आदेशस्थाने उद्भाव प्रसंगे चेत यासुटो गीत वचनास्य अर्थात अत्र यासुट गित्वं कृतं वर्तते यासुट इति आगमः यदागमः तद्गुणीभूता तद्ग्रहणे गृह्यन्ते इति रीत्या लिङ्लकार विषये यदा भवेत् इत्यादिकं भवति तदा तत्र गिद्वत् क्रियते गिद्वद्भावः भवति अत्र ङित्वात् अत्र गुणादिनिषेधः स्वयमेव स्यात् यद् एवं तत्र यासुटः तत्र लिङ्गः विधानात् तत्स्वयमेव ङित्वं यासुटि आगच्छेत् पुनः तत्र ङित् ग्रहणं किमर्थम् तदेव ङित् ग्रहणं तत्र व्यर्थीभूयते तत्र ज्ञायते यद् ङिदादेशाः ङितः न भवन्ति एवं तदा चिन्त्यते यदा ङिदादेशः ङित् न भवति तर्हि नित्यं ङितः अत्र नित्यं ङितः इति सूत्रेण तत्र सकारस्य वकारस्य लोपः भवति इतस्य निकारस्य लोपः भवति तत् कथं स्यात् तदा उच्यते ङितः यत् कार्यं तद्भवति ङित् यत् कार्यं तन्न भवति अर्थात् ङिदुद्देशकं यत् कार्यं तत्तु जायते किन्तु ङित् निमित्तकं यत् कार्यं तन्न प्रवर्तते इत्यर्थः तर्हि अनेन किमर्थम् एतद् वचनं भवति यद् ङितः यत् कार्यं तद्भवति ङित् यत् कार्यं तन्न भवति तर्हि एतद् वचनं किं स्वीकार्यं वा किं वक्तव्यमेतत् नहि कथम् अनुच्यमानं गम्यते यदा एतद् न भवति तर्हि एतत् समाधानं कथं क्रियेत तदा उच्यते यासुटः ङित् वचनात् अपर्याप्तश्चैव हि यासुट् समुदाय संज्ञत्वे ङितं चयनं करोति तस्यैतत् प्रयोजनं ङितः यत् कार्यं तत् यथा स्यात् ङित् यत् कार्यं तन्माप्नोति अर्थात यासुटः ङित् वचनं यत् वर्तते तेनैव ज्ञायते अपर्याप्तश्चैव हि यासुटः समुदाय संज्ञत्वे अर्थात यासुटः समुदाय संज्ञितकरणस्य प्रयोजनम् अपर्याप्तं वर्तते यतोहि तत्र स्वयमेव ङित्वं तत्र आगच्छेत् तत्र लिङ्गं लकारमादायैव पुनः अत्र ङित् ग्रहणम् अत्र करोति तत् प्रयोजनम् एतदेव वर्तते ङितः यत् कार्यम् अर्थात ङिद्देशकं यत् कार्यं तत् भवति ङिन्निमित्तकं यत् कार्यं तन्न भवति ङिन्निमित्तकार्य विधानायैव यासुटः ङित्करणं वर्तते एवं रूपेण ज्ञापने सति तस्य समाधानं जायते अतः तत्र न दोषः भवति इत्थम् अत्र समाधानं भाष्यकारेण सम्यक्तया विहितम् अतः एतस्मिन् सूत्रे किङिति च इति सूत्रे तन्निमित्तग्रहणं करणीयम् एतत् सिद्धं वर्तते अनेन व्याख्यानेन अच्छा इत्थमपि सिद्ध्यति यत् तत्र ङित् लकारम् आदाय तत्र तिवादिषु तत्र ङित्वं प्राप्य पुनः तन्निमित्तकः गुणवृद्धेः प्रतिषेधः न भवति इत्थं समाहितम् अपरं सूत्रं वर्तते दीधि बेवी टाम् एतत् सूत्रं दीधिं बेविंग इति धातु भवतः तत्र निषेधं विदधाति तत्र दीधिंग इति धातुः वेविंग इति धातुः द्वयं वर्तते तत्र दीधि इति धातुः यः भवति दीधिं दीप्ति देवनयोः इति धातुः एवं तत्र वेविंग इति धातुः भवति सः तत्र वेतिना तुल्ये एवं रूपेण तत्र अर्थे वर्तते तत्रापि देधिं वेविंग एवं इट् अत्र देधिं वेविंग एवं इट् दीधिं च वेविंग च इट् च इति देधि वेवि टाम् अत्र एतत् सूत्रमपि अशुद्धं प्रतीयते कथम् अत्र अल्पास्तरम् इति नियमात् अत्र दीधी च वेवी च इट् च इति देधि वेवि टः ताम् देधि वेवि टाम् दीधि वेवि टाम् इति भवति अत्र
इट् यः वर्तते सः अल्पाच् भवति। अतः एतस्य पूर्वप्रयोगः स्यात् इट् देधि वेव्याम् इति भवितव्यं सूत्रम्। कथं दीधि वेविटाम् इति सूत्रम् इति तत्र प्रश्नः भवति। अत्र समाधीयते यत्र दीधि वेवि इति तु धातु वर्तेते, किन्तु इट् इति अत्र आगमः गृह्यते, न तु प्रत्ययः। यतोहि प्रत्यया तत्र आगमापेक्षा प्रत्ययस्य प्राधान्यं वर्तते। धातोः तत्र नहीं धातुः नास्ति, अत्र स आगमः वर्तते, धातुर्नास्ति। इट् किट् कटि गतौ इत्यत्र इट् धातुः वर्तते। तो सहचरिता सहचरितयोः सहचरितस्य ग्रहणम् इति रीत्या अत्रापि इट् इति पदेन इट् किट् कटि गतौ घटकः यः इट् धातु तस्य ग्रहणम् अत्र करणीयम्। किन्तु न क्रियते। कथं न क्रियते? अतएव अनेन इव सूत्रकारः सूचयति यत् इट् धातुः स्यात् तर्हि एतस्य पूर्वप्रयोगः स्यात्, किन्तु पूर्वप्रयोगः भाष्यकारेण कृतः वर्तते। अनेन ज्ञायते अत्र इट् इत्यस्य धातुत्वेन ग्रहणं नास्ति, अपितु आगमत्वेन ग्रहणम् अस्ति। धातुः प्राधान्यत्वात् प्रथमस्य च सत्त्वात् दीधि इति पूर्वनिपातः, तदनन्तरं वेवि इत्यस्य निपातः, अनन्तरम् आगमभूतत्वात् इटः पश्चान्निपातः, फलतः दीधि वेविटा इति सूत्रस्य स्वरूपं सिद्ध्यति। एतदपि सूत्रं तत्र भगवता भाष्यकारेण विशेषतः कात्यायनेन प्रत्याख्यातं वर्तते। कस्य प्रत्याख्यान प्रकारः, किम् इदं सूत्रं प्रत्याख्यातं भवति अथवा न भवति, भवच्चेत् कया रीत्या भवति, न भवच्चेत् कया रीत्या भवति, एतस्य विषये तत्र श्वः वयं तत्र विचारं कर्ता स्मः। अद्य अत्रै विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।